समन्ता चक्रवालेषु अत्रागच्छन्तु देवता सद्धम्मं मुनिराजस्य सुनन्तु सङ्गमुक्तं परितस्सवनकालो अयं वदन्ता परितधम्मस्सवनकालो अयं वदन्ता परितधम्मस्सवनकालो अयं वदन्ता नमो तस्स भगवतो अरहतो सम्मा सम्बुद्धस्स नमो तस्स भगवतो अरहतो सम्मा सम्बुद्धस्स नमो तस्स भगवतो अरहतो सम्मा सम्बुद्धस्स एवं बुद्धं सरणतानं धम्मं संगं च भिक्खवो भयं वाचं वितत्तं वा लोमहंसो न हिष्यति एतेन सच्च वचेन पासुतं रत्नत्रयम् एतेन सच्च वचेन पासुतं रत्नत्रयम् एतेन सच्च वचेन पासुतं रत्नत्रयम् एवं मे सुतं एकं समयं भगवा सावत्यं विहरति चेतवने अनाथ पिण्डिकस्य आरामे अतको अन्यतरा देवता अभिकन्ताय रत्या अभिकन्तवन्ना केवलकपं चेतवनं ओभासिन्वा येन भगवातेनुपसङ्गमि उपसङ्गमिन्वा भगवन्तं अभिवादितिन्वा एकमन्तं नरासि एकमन्तं पिता कोसा देवता भगवन्तं गातायाज्य भासि बहुदेवा मनुस्सा च मङ्गलानि अचिन्तयुम् आकङ्कमाना सुतानं ब्रूहि मङ्गलमुत्तमम् असेवना च बालानं पण्डितानं च सेवना पूजा च पूजनीयानं एतं मङ्गलमुत्तमम् पतिरूपदेशवासो च कुम्भे च कत पुण्यता अत्र सम्मापनीति च एतं मङ्गलमुत्तमम् बाहुसच्चं च सिप्पं च विनयो च सुसिङ्कितो सुभाषिता च वाचा एतं मङ्गलमुत्तमम् माता पितुः पट्टानं पुत्रदारस्य सङ्गो अनाकुला च कमन्ता एतं मङ्गलमुत्तमम् दानञ्च धम्मचर्या च ज्ञातकानञ्च सङ्गो अनवचानि कम्मानि एतं मङ्गलमुत्तमम् आरतिविरतिपापा
मच्छपानाच संयमो अपमादोच दम्मेसु एतं मंगलमुत्तमं गारवोच निवातोच संतुट्टीच कतन्युता कालेन धम्म सवनं एतं मंगलमुत्तमं कांतीच सोचस्ता समनानंच दसनं कालेन धम्म साकच्छा एतं मंगलमुत्तमं तपोच ब्रह्मचर्यंच अरिय सच्चान दसनं निब्बान सच्चि किरियाच एतं मंगलमुत्तमं पुट्टस लोक दम्मे चित्तं यस्न कंपति असोकं विरजं के मम एतं मंगलमुत्तमं एतादिसानि कत्वान सब्बतमपराजिता सब्बत सुत्तिं गच्छन्ति तं तेसं मंगलमुत्तमन्ति एतेन सच्च वच्चेन सुत्तिते होतु संबदा एतेन सच्च वच्चेन सबरोगो विनस्तु एतेन सच्च वच्चेन सब भयो विनस्तु एतेन सच्च वच्चेन सब दोषो विनस्तु यानीद भूतानि समागतानि बुम्मानि वायानि वन्तलिके सब्बेव भूता सुमना भवन्तु अतोपि सकच्च सुनन्तु भासितं तस्माहि भूतानि सामेत सब्बे मित्तं करोत मानुषयापचाय दिवाच रत्तोच हरन्ति बलिं तस्माहि निरक्त अपमत्ता यं किञ्चि वित्तं इदवावरंवा सक्येषु वायं रत्नं पनीतं ननो समं अति तथागतेन इदंपि बुद्धे रत्नं पनीतं एतेन सच्चेन सुवत्ति होतु कायं विरागं अमतं पनीतं यदच्च गासक्य मुनि समाहितो नते न धम्मेन समत्ति किञ्चि इदंपि धम्मे रत्नं पनीतं एतेन सच्चेन सुवत्ति होतु यं बुद्धसिद्धो परिवन्नयेषुचिं समाधिमानन्तरिकन्यमाहु समाधिनातेन समोन विच्छति इदंपि धम्मे रत्नं पनीतं एतेन सच्चेन सुवत्ति होतु ये पुगलाट सतं पसत्ता चत्तारेतानि युगानि हन्ति ते दक्षिणेया सुगतस्य सावका एतेषु दिन्नानि महाबलानि इदंपि संगे रत्नं पनीतं
एतेन सच्चेन सुवत्ति होतु। ये सुप्रयुत्ता मनसा दल्लेन निखामिनो गोतम शासनम् हि ते पत्तिपत्ताम तं विगैर लद्दामुधानि बुतिं बुञ्चमाना इदम्पि संगे रतनं पनीतं एतेन सच्चेन सुवत्ति होतु। यतिन्द कीलो पटविं सितोसिया चतुम्बिवा देवी असंपकंपियो ततूपमं सपुरिसं वदामि यो अरिय सच्चानि अविच्च पस्ति इदम्पि संगे रतनं पनीतं एतेन सच्चेन सुवत्ति होतु। ये अरिय सच्चानि विभावयन्ति गंभीर पन्येन सुदेशितानि किंचापि ते हन्ति बुसप्पमत्ता न ते भवं अर्थमं आदियन्ति इदम्पि संगे रतनं पनीतं एतेन सच्चेन सुवत्ति होतु। सहावस्स दस्सन संपदाय तयस्सु धम्मा जहिता भवन्ति सकाय दिति विचिकिच्छितञ्च सीलब्धं वापि यदत्ति किञ्चि चतुरपाये च विप्रमुत्तो चचाभिधानानि अवबोधातुम् इदम्पि संगे रतनं पनीतं एतेन सच्चेन सुवत्ति होतु। किञ्चापि शोकं मं करोति पापकं कायेन वाचा उदचेतसा वा अबम्बोसु तस्स पटिच्चादाय अबम्बतादित्पदस्वन्ता इदम्पि संगे रतनं पनीतं एतेन सच्चेन सुवत्ति होतु। वनप्रगुम्बे अतापुस्सितगे गिम्मानमासे पटमस्मिं गिम्मे ततूपमं धम्मवरं अदेशै निब्बानगामिं परमं हिताय इदम्पि बुद्धे रतनं पनीतं एतेन सच्चेन सुवत्ति होतु। वरो अरण्यो वरदो वराहरो अनुत्तरो धम्मवरं अदेशै इदम्पि बुद्धे रतनं पनीतं एतेन सच्चेन सुवत्ति होतु। कीनं पुराणं नवं नत्ति संभवं विरत चित्तायति के भवस्मिं ते कीन बीजा विरुल्लिच्छन्दा निब्बन्ति धीरायतायं प्रदीपो इदम्पि संगे रतनं पनीतं एतेन सच्चेन सुवत्ति होतु। यानीद भूतानि समागतानि बुम्मानि वायानि वान्तलिके तथागतं देव मनुस्स पूजितम्
බුද්ධං නමස්සාම සුවත්ති හෝතු යානීද භූතානි සමාගතානි බුම්මානිවායානිවන්තලිකේ තථාගතං දේව මනුස්ස පූජිතං ධම්මං නමස්සාම සුවත්ති හෝතු යානීද භූතානි සමාගතානි බුම්මානිවායානිවන්තලිකේ තථාගතං දේව මනුස්ස පූජිතං සංඝං නමස්සාම සුවත්ති හෝතු ඒතේන සච්ච වචේන සම්බ රෝගෝ විනස්සතු ඒතේන සච්ච වචේන සම්බ දෝසෝ විනස්සතු ඒතේන සච්ච වචේන සම්බ භයෝ විනස්සතු කරණීය මත් කුසලේන යන්තං සන්තං පදං අභිසමෙච්ච සක්කෝ චූච සූචූච සුවචෝ චස්ස මුදු අනතිමානි සන්තුස්ස කෝච සුබරෝච අපකිච්චෝච සල්ල උකවුන්ති සන්තේන්ද්‍රයෝච නිපකෝච අපගම්බෝ කුලේසු අනනුගින්දෝ නච්චකුත්තං සමාචරේ කිංචේන විඤ්ඤෝ පරේ උපවදීයුං සුඛිනෝ වාකේ මිනෝ හොන්තු සබ්බේ සත්තා භවන්තු සුඛිතතා යේකේචි පාන භූතත්ති තසා වාතාවරාවාන වසේසා දීගා වායේ මහන්තාව මච්චිමා රස කානු කතුලා දිට්ඨා වායේ අද්දිට්ඨා යේච දුරේ වසන්ති අවිදුරේ භූතාවා සම්භවේසීවා සබ්බේ සත්තා භවන්තු සුඛිතතා නපරෝ පරං නිකුම්බේත නාති මඤ්ඤේත කත චිනං කංචි ව්‍යාරෝසනා පටිග සංඥා නාඤ්ඤ මඤ්ඤස්ස දුක්ඛ මිච්ඡේය මාතා යතා නියම් පුත්තං ආයුසායක පුත්ත මනුරක්කේ ඒවම්පි සම්බ භූතේසු මාන සම්භාවයේ අපරිමානං මෙත්තංච සම්බ ලෝකස්මින් මාන සම්භාවයේ අපරිමානං උත්තං අදෝච තිරියංච අසම්බාදං අවේරං අසපත්තං තිටිරං චරං නිසින්නෝවා සයානෝවා යාවතස්ස විගතමින්දෝ ඒතං සතින් අදිටෙය බ්‍රහ්මවේතං විහාරං ඉදමාහෝ දිටිංච අනුපගම්ම සීලවා දස්සනේන සම්පන්නෝ කාමේසු විනෙයගේදං නහි ජාතු ගව්ව සේයං පුනරේතීති ඒතේන සච්ච වචේන සුත්තිතේවෝතු සම්බදා ඒතේන සච්ච වචේන සුත්තිතේවෝතු සම්බදා ඒතේන සච්ච වචේන
सुतिते होतु संबदा। तन्नं करो महावीरो मेदं करो महायसु शरणं करो लोकहितो दीपं करो चुतिन्दरो कुंडन्यो चन पामको मंगलो पुरिसा सबो सुमनो सुमनो दीरो रेवतो रतिवंदनो सोभितो गुण संपन्नो अनोमदस्सी चनुत्तमो पदुमो लोक पच्चोतो नारदो अरसारती पदुमुत्तरो सत्सारो सुमेदो अग्गुंगलो सुचातो संबलोकंगो पियदस्सी नरासभो अत्तदस्सी कारुणिको दम्मदस्सी तमोनुदो सिद्धतो अस्मो लोके तिस्सो अरद संवरो पुस्सो अरद संबुद्धो विपस्सी च अनुपमो सिकी संबहितो सत्ता विश्वो सुखदायको ककुसंदो सत्वाहो कोणागमनो रणंचभो कस्सपो सिरिसंपन्नो गौतमो सक्यपुंगवो तेसं सच्चेन सीलेन कांतिमेत्त बलेन च त्वेपितं अनुरक्खन्तु आरोग्येन सुखेन च तेसं सच्चेन सीलेन कांतिमेत्त बलेन च त्वेपितं अनुरक्खन्तु आरोग्येन सुखेन च तेसं सच्चेन सीलेन कांतिमेत्त बलेन च त्वेपितं अनुरक्खन्तु आरोग्येन सुखेन चाति। सब्बेतियो विवच्छन्तु सब्बरोगो विनस्सतु माते भवत्तन्तरायो सुखी दीर्घायुको भव भवतु सब्ब मंगलं रक्खन्तु सब्ब देवता सब्ब बुद्धानु भावेन सदा सुति भवन्तु ते भवतु सब्ब मंगलं रक्खन्तु सब्ब देवता सब्ब धम्मानु भावेन सदा सुति भवन्तु ते भवतु सब्ब मंगलं रक्खन्तु सब्ब देवता सब्ब संगानु भावेन सदा सुति भवन्तु ते सब्बे बुद्धा बलवत्ता पच्चेकानञ्च अम्बलम् अरहन्तानञ्च तेजेन अक्कम्बन्धामि सब्बसु नक्खत्तयक् भूतानं पापग्गः निवारणा परितस्सानुभावेन हन्तु ते समुपद्वे आकाशट्टा च बुम्मट्टा देवानाग महितिका पुण्यन्तं अनुमोदित्वा चिरं रक्खन्तु शासनं आकाशट्टा च बुम्मट्टा देवानाग महितिका पुण्यन्तं अनुमोदित्वा चिरं रक्खन्तु देशनं आकाशट्टा च बुम्मट्टा देवानाग महितिका पुण्यन्तं अनुमोदित्वा
चिरं रक्खन्तु त्वं सदा।